अभिनन्दनं करोमि। आकाशवाण्यां संस्कृत साप्ताहिकी कार्यक्रमस्य नूतने अंके संस्कृतानुरागिणां श्रोतॄणां भवतां कार्यक्रम प्रस्तोत्री अहं साधना शर्मा। कार्यक्रमम् आभूषयन्तः श्रोतारः भवद्भिः भाति कार्यक्रमः इतोऽपि केन कः शोभते सुभाषिते भाषते अस्माकं सहयोगिनी निधि छाः। दुग्धेन धेनुः कुसुमेन वल्ली शीलेन भार्या कमलेन तोयम् गुरुं विना भाति न चैव शिष्यः शमेन विद्या नगरी जनेन। भक्ताः श्रोतारः सद्यः एव विजयदशमी पर्व आमान्यते। नवसिद्धिप्रदात्र्याः स्तुतिं प्रस्तौति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् देव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। विश्वेश्वर्याः स्तुतिः रसामृतं पीत्वा पीत्वा भक्तिभावेन आप्लुताः वयं प्रियाः श्रोतारः इदानीम् अखिल विश्वस्य साप्ताहिक वार्ताः आदाय समुपस्थिता अस्ति अस्माकं सहयोगिनी डॉक्टर सुषमा कुमारी। भारतीय जनता पार्टी इति दलेन हरियाणा विधानसभीय निर्वाचन परिणामेषु तृतीयवारम् ऐतिहासिकं विजयम् अधिगतम्। जम्मूकश्मीरे च नेशनल कॉन्फ्रेंस कांग्रेस संयुतेः प्रशासनं विरचितम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रोक्तं यत् हरियाणा निवासिनः विकास सुशासनं प्रकरणे भारतीय जनता पार्टी इति दलाय तृतीयवारं प्रशासन विरचनस्य सुअवसरः प्रदत्तः। इदानीं विश्वभाषायाः संस्कृतभाषायाः प्रसारकाः प्रचारकाश्च श्रीमन्तः सुशीलवर्याः सन्ति संवादाय। संवादं च साधयति अस्माकं सहयोगी युवकविः युवराज भट्टराई। आयान्तु शृणुमस्तावत् तेषां विचाराणि। नमो नमः। अद्य अस्माभिः साकं विशिष्टसंवादाय समुपस्थितो वर्तते प्रसिद्धः संस्कृतसेवकः संस्कृतवाङ्मयस्य विद्वान् संस्कृतभारती इति विश्वविख्यातसंस्थायाः प्रान्तसहमन्त्री डॉक्टर सुशीलकुमार महोदयः। सुशील महोदय नमांसि। अतोऽहं जिज्ञासामि यद् अद्य यदा वयम् एकविंश्यां शताब्द्यां वैश्वीकरणं भूमण्डलीकरणं च सम्मुखीकुर्मः तदा अस्मिन् विचित्रे विशिष्टे च सामाजिक परिवेशे संस्कृतस्य का भूमिका विश्वमञ्चे भवेद् इति विषये संस्कृतभारती संस्था कीदृशं मानकं कार्यं कुरुते? शोभनः प्रश्नः उत्थापितः भवता युवराज महोदय। वस्तुतः संस्कृतं नाम किम्? संस्कृतं तु भाषा अस्ति एवं यस्यां सर्वे विचाराः समाहिताः। सत्यम्। अस्माकं ऋषिभिः पूर्वजैः यत् तपः कृतं तस्य भण्डारः अस्ति अस्यां भाषायां निहितम्। एवं अतः विश्वे शान्ति स्थापनाय एषा भाषा पठनीया। संस्कृत भारती द्वारा संपूर्ण विश्वे संस्कृत संभाषण आंदोलनं प्रचाल्यते। सत्यम्। संपूर्ण विश्वे जनाः संस्कृतेन वदेयुः। एवं संस्कृतं यदा ते वदन्ति तदा तेषाम् अन्तःकरणे एकः भ्रातृभावः उत्पन्नः भवति। यत्
भारतस्य यः विचारः अस्ति वसुधैव कुटुम्बकम्। सत्यं। सः एव विचारः सर्वेषु देशेषु संस्कृत सम्भाषण माध्यमेन संस्कृत भारती प्रसारयति। एवं मित्रस्य चक्षुषा समीक्षा। निश्चयेन। अधुना वयं पश्यामः विश्वे युद्धानि प्रचलन्ति। एवं। एतस्मिन् काले तु वसुधैव कुटुम्बकं यः विचारः अस्ति स इतोपि अत्यन्त अनिवार्यम् अस्ति। एवं। जनाः यदा यः पुरतः देशः अस्ति तस्य जनं यदि भ्रातृरूपेण पश्यन्ति सत्यं तदा ते तेन सह आत्मीयताम् अनुभवन्ति। एवं। संस्कृत भारती कार्यकर्ता यदा सम्पूर्ण विश्वे कार्यं करोति एवं तदा सः भ्रातृभावम् उत्पादयति सर्वेषु जनेषु। एतदेव अस्ति संस्कृत भारती कार्यं, विश्वशान्तिस्थापनं, विश्वस्य पोषकं च। एवं तर्हि भवद्भिः अत्र प्रतिपादितं यत् विश्वं सौहार्दमयं भवतु इति। निश्चयेन। एवं संस्कृतेन तत् विधातुं शक्यते। अस्तु, शोभनं भवद्भिः अत्र प्रत्युत्तरितं। तावत् मान्य महोदय, एकविंशे शताब्दीस्मिन् वयं न केवलं पारम्परिकरीत्या अपि तु वैद्युतिक अन्तर्जाल प्रविधि संयोगेन प्राविधिक प्रकल्पेन च सारल्येन निजविचारान् अनुभवान् प्रतिक्रियाः च सर्वत्र सर्वजनेषु प्रतिपादयितुं प्रापयितुं च समर्हाम। अस्मिन् सन्दर्भे संस्कृतवाङ्मयस्य प्रसारे एतद् आधुनिकं साधनं कियदस्ति उपकारकं कृपया उच्यताम्। अथ च किं संस्कृतभारत्याः कार्यकर्तारः एतैः माध्यमैः कथं संस्कृतं प्रसारयन्तु वर्तन्ते तद्विषये अपि किञ्चित् उच्यतां तावत्। निश्चयेन सत्यम् उक्तं भवता। एतस्मिन् समये तकनीकी प्रयोगः अधिकः। एवं। एतस्य लाभः संस्कृताय अपि प्राप्तः। सत्यम्। अस्माकं कार्यकर्तारः विभिन्नाः कक्षाः चालयन्ति। एवं। पत्राचारद्वारा संस्कृतं योजनायां प्रायशः 80,000 जनाः संस्कृतं पठन्ति। एवं। ते गृहे स्थित्वा पठन्ति। ये कदापि बहिरागन्तुं न शक्नुवन्ति अथवा येषां पार्श्वे समयाभावः भवति, एवं। ते अस्माकं पत्राचार योजनायां सहभागितां स्वीकृत्य संस्कृतं पठन्ति। एवं। वयम् ऑनलाइन माध्यमेन तान् पाठयामः। एवं। छात्राः गृहे उपविश्य अस्माकं पुस्तक माध्यमेन, एवं। अस्माकं पुस्तकानि तेषां समीपे भवति, ऑनलाइन कक्षाद्वारा संस्कृतस्य अध्ययनं कुर्वन्ति। एवं। अस्माकं सम्भाषण पत्रिका माध्यमेन लक्षाधिकाः पाठकाः सन्ति। एवं। ऑनलाइन पत्रिका अस्ति। अहं चिन्तयामि एतस्मिन् काले विश्वे सर्वतो अधिकाः पाठकाः सम्भाषण सन्देश पत्रिकायाः एव अस्ति। संस्कृत माध्यमेन या पत्रिका वर्तते। एवं। सत्यं। तकनीकेः यथा काचित् भौगोलिक सीमा न भवति तथा एव संस्कृत भाषायाः विचाराणाम् अपि काचित् भौगोलिक स्थितिः सीमा नास्ति। सोशल मीडिया इति माध्यमेन अपि अस्माकं संस्कृत भारती फेसबुक पेज माध्यमेन प्रतिदिनं भारतीय ज्ञान परम्परायाः विचारान् तत्र प्रसार्यन्ते। निश्चयेन वयं प्रसारयामः। कारणं संस्कृत भाषायां ये विचाराः निहिताः सन्ति ते तु इदानीं पाण्डुलिपि मध्ये सन्ति। 64 लाख पाण्डुलिपयः अप्रकाशितः। ते विचाराः समाजस्य पुरतः आगच्छेयुः। एतदर्थम् अस्माकं सोशल मीडिया पेज द्वारा सर्वत्र प्रसार्यते प्रतिदिनम् एकैक विषयः। एवम् अत्र भवद्भिः प्रोक्तं यत् 80,000 जनाः अन्तर्जालमाध्यमेन पठन्ति। ते किं केवलं भारतीयाः एव सन्ति अथवा बहिस्तात् वैदेशिकाः अपि सन्ति? ते भारतीयाः अपि सन्ति, वैदेशिकाः अपि सन्ति। एवं। ते 8 भाषासु संस्कृतं पठन्ति, 8 भाषामाध्यमेन। अस्तु। यथा हिन्दी, आङ्ग्लं, मराठी, कन्नड, मलयालम, तेलुगु एवं इत्यादि भाषामाध्यमेन अपि ते पठन्ति। वैदेशिक भाषासु स्थानीय भाषासु च संस्कृतं। वैदेशिक भाषासु केवलं आङ्ग्लभाषामाध्यमेन पाठ्यते। एवं। अन्यः तु भारतीय भाषा एव। एवम्। अस्तु, एतत् खलु नवीनम् अत्र अस्माभिः ज्ञातं यत् 80,000 अन्तर्जालमाध्यमेन पठन्ति। अत्र संस्कृतभारत्या उपकारः एव जनेषु खलु संस्कृतमाध्यमेन। अस्तु सुशीलवर्य, व्यक्त्येव भवान् यत् संस्कृतस्य देवभाषात्वं सर्वैः महर्षिभिः मनीषिभिः च स्वीकृतं प्रख्यापितं च। अस्याः भाषायाः अध्ययनेन नरोऽपि देवत्वं दिव्यत्वं च विन्देद् इति शुद्ध्याम् अनुभवः। परन्तु आधुनिके काले केचन संस्कृताध्यायिनः हीनं मन्यतया ग्रस्ताः परिलक्ष्यन्ते। नैके शास्त्रव्युत्पन्नाः अपि संस्कृतविषयाणां गौरवातिरेकम् अजानानाः संस्कृतविद्वेषीकृतोपलम्भान् तूष्णीं सहन्ते। एतादृशेभ्यः जनेभ्यः संस्कृतविषयाणां माहात्म्यबोधनेन गौरवानुभवः कथं भवेत् तद्विषये भवतः किमस्ति मन्तव्यम्? अथ च संस्कृतभारती किं करोति? भवद्भिः सत्यम् उक्तम्। अस्मिन् अस्माकं मतं भिन्नमस्ति। एवं। यत् ये संस्कृताध्ययिनः सन्ति एवं ते
हीनतां न अनुभवन्ति। अस्तु। ये अनुभवन्ति ते संस्कृतस्य अध्येतारः न सन्ति। एवं इत्युक्ते यही संस्कृतं गभीरतया अधीतं तेषाम् अन्तःकरणे गौरवं स्वमेव आयाति। एवं कारणं तेषाम् अन्तःकरणे ज्ञानस्य आत्मविश्वासः अस्ति, प्राचुर्यमस्ति तत्र ज्ञानस्य। ये किञ्चित् जानन्ति, किञ्चित् पठितं, किञ्चित् दृष्टं पुस्तकम् एकवारं, ते अपि आत्मानं चिन्तयन्ति वयं तु संस्कृतज्ञः, यद्यपि तैः न गम्भीरम् अधीतं, तर्हि तेषाम् अन्तःकरणे आत्मविश्वासः कथम् आगच्छेत्? अस्तु। एतस्मात् ये गभीरतया अध्ययनं कुर्वन्ति, वयं सर्वत्र समाजे पश्यामः, ते सर्वदा अपि गौरवेण आत्मानम् अनुभवन्ति। कारणं ते समाजे नैतिकताम् उत्पादयन्ति, ते समाजस्य आदर्शः भवन्ति, ते समाजस्य एकं सांस्कृतिक राजदूत रूपेण मार्गदर्शनं कुर्वन्ति। कारणं ते सहस्राधिक वर्षेभ्यः या अस्माकं सांस्कृतिक परम्परा प्रचलति तस्याः राजदूताः सन्ति। अतः संस्कृतज्ञाः यदा गम्भीरतया अध्ययनं कुर्वन्ति, आत्मविश्वासः वर्धते, तेषाम् आत्मविश्वासमाध्यमेनैव समाजस्य अपि आत्मविश्वासः वर्धते। अतः वयं वक्तुं शक्नुमः यत् अधुना अपि ये संस्कृतज्ञाः सन्ति ते तपः कुर्वन्तः सन्ति, तेषां तपसा एव अधुनापि भारते नैतिकता सदाचारः इति दृश्यते। एतस्मात् वयं वदामः संस्कृतं भारतस्य आत्मा अस्ति, तथा च संस्कृतज्ञाः तस्याः आत्मनः राजदूताः सन्ति। एवं तर्हि अत्र भवद्भिः प्रोक्तं ये गूढगम्भीरज्ञानं धरन्ति ते खलु आत्मानं गौरवान्वितमेव अनुभवन्ति। ते कदापि हीनतां न अनुभवन्ति, कारणं ते जानन्ति किमर्थं ते संस्कृतं पठन्तः सन्ति। कारणं यदा ते संस्कृतं पठन्ति तदा ते भारतस्य गौरवाय, भारतस्य संस्कृतेः रक्षणाय संस्कृतं पठन्तः भवन्ति, भारतस्य रक्षणाय ते संस्कृतं पठन्तः सन्ति। तथा च यथा एकः सैनिकः सीम्नः उपरि भारतस्य रक्षां करोति, सः आत्मानं गौरवान्वितम् अनुभवति, तथा एव कश्चन संस्कृतज्ञः यदा संस्कृतं पठति सः अपि तथा एव चिन्तयति अहं भारतस्य गौरवस्य रक्षार्थं संस्कृतं पठामि, संस्कृतसैनिकः इति। निश्चयेन एवं भवद्भिः खलु अतीव सुष्ठु प्रतिपादितम् अत्र। अस्तु, नूनमेव सान्दर्भिकम् अत्र भवद्भिः प्रोक्तम्। अस्तु सुशील महोदय, संस्कृतभाषायां प्रतिपादितानां विषयाणां व्यापकता जनसामान्यैः प्रतिपादयितुं तु अशक्यमेव। संस्कृतभाषा प्रणीतानां वेदांग उपनिषद ब्राह्मण आरण्यक धर्मशास्त्र पुराण इतिहास दर्शन योग आयुर्वेद शिल्प वास्तुशास्त्र अर्थशास्त्र खगोल भूगोल चेत्यादि विषयाः केचन येन केनापि प्रकारेण समाजस्य उपकाराय प्रयोक्तुं शक्येरन् इति विषये संस्कृतभारत्याः कीदृशोऽस्ति दृष्टिकोणः? कृपया तद्विषये अपि किञ्चित् प्रतिपाद्यतां। मया अत्र विषयाः अपि उल्लेखिताः। भवद्भिः यदुक्तं निश्चयेन सान्दर्भिकः प्रश्नः उपस्थापितः भवता। संस्कृतभारती द्वारा तु 1997 वर्षे एव एका संस्कृते विज्ञानम् इति विषयम् अधिकृत्य प्रदर्शनी निर्मिता आसीत्। एवं तस्याम् अद्यतन शिक्षा व्यवस्थायाः 150 विषयाणां समावेशः कृतः आसीत्। तत्र वर्णितमासीत् यत् कथम् अस्माकं पूर्वजैः सर्वेषु विषयेषु कार्यं कृतम्। अद्य सः एव विषयः अस्माकं प्रेरणया राष्ट्रियशिक्षानीतौ भारतीय ज्ञान परंपरा माध्यमेन समावेशः कृतः। अद्य सर्वेषां विषयाणां पुस्तकानि लिख्यमानानि सन्ति। तत्र वयं पश्यामः यत् संस्कृत भाषायाः ग्रन्थानां सन्दर्भः स्वीक्रियमाणाः सन्ति। संस्कृत भाषायां तु सर्वे विषयाः निहिताः। संस्कृतेन समाजस्य उपकारः पूर्वकालतः एव क्रियमाणः अस्ति, अद्यापि क्रियमाणमस्ति। अद्यापि योगः जनानां स्वास्थ्यरक्षणाय विश्वपटले दृश्यमानः अस्ति। सत्यम्। आयुर्वेदः तु सर्वेषां संज्ञाने अस्ति एव। तथा च कोरोना काले भारते लक्षशः जनानां प्राणरक्षा आयुर्वेदेन एव जाता। विभिन्नः कथावाचकाः संस्कृतस्य विचारैः समाजे नैतिकतां सदाचरणं च आनयन्तः सन्ति। सत्यम्। यस्मात् कारणात् समाजे एकः परिष्कारः अपि जायमानः अस्ति विचाराणां द्वारा। अधुना प्राकृतिक चिकित्सा अपि समाजे दृश्यते। एषा चिकित्सा पद्धतिः अपि अस्माकं संस्कृतेन लिखितस्य ग्रन्थानाम् उपरि आधारिता अस्ति। अनेके बहवः विषयाः सन्ति ये वक्तुं शक्याः। अतः वक्तुं शक्यते यत् अद्य अपि समाजस्य प्रत्येकमपि जनस्य जीवने संस्कृताधारिता ज्ञानपरम्परा समाविष्टा अस्ति।
भवता संवादाय समयः कल्पितः एतदर्थं भवते अकैतव धन्यता वचांसि निवेद्यन्ते। तत्र भवते युवविदुषे युवराजाय आकाशवाणी दलाय च सन्तु मे मङ्गलकामः। धन्यवादाः। सुशीलवर्याणां साक्षात्कारं सरल संस्कृत भाषायां श्रुत्वा संस्कृत भाषा सरला भाषा नैव क्लिष्टा न च कठिना पंक्तिरपि अस्माभिः साक्षात् कृता। इदानीं प्रियाः जागरूकाः श्रोतारः संस्कृत जगतः विधीयमानाः नाना गतिविधयः उपस्थाप्यन्ते अस्माकं सहयोगिना कृष्ण प्रसाद उपाध्यायेन। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय ग्लोबल संस्कृत फोरम इत्येतयोः संयुक्त तत्त्वावधाने सर्वदर्शन विभाग पक्षतः शब्दार्थ संबंध विचारेति विषये पाक्षिकी ई-संगोष्ठी समनुष्ठिता। आयोजनं च सितंबर मासस्य 27 दिनाङ्के सन्ध्यायां 5 वादने अभवत्। वेदास् एंड कम्प्यूटेशनल लिंग्विस्टिक्स पॉसिबिलिटीज एंड चैलेंजेस इति विषयमवलम्ब्य बाबा साहेब भीमराव अम्बेडकरेति केन्द्रीय विश्वविद्यालयस्य संस्कृत अथ वैदिकाध्ययन प्रभागः त्रिपुरा विश्वविद्यालयस्य च संस्कृत प्रभागः इत्येतयोः संयुक्त तत्त्वावधाने श्री वेंकटेश्वर वैदिक विश्वविद्यालय तिरुपतिः इत्यस्य च सान्निध्ये आभासीय माध्यमेन विशिष्टोद्बोधनवर्गः समनुष्ठितः। आयोजनमिदम् अस्य मासस्य 6 दिनाङ्के प्रातरेव सम्पन्नम्। नमो नमः। संस्कृत जगतः विषये वार्ताः श्रुताः। बालाः महत्वपूर्णाः निधयः भविष्यस्य च आशाः। श्रावयामि बाल मनोवल्लरी इति भागे डॉक्टर अम्बरीश कुमार मिश्र विरचितां बालकविताम्। समतोषकरी जनपोषकरी जडता विपदा क्षणमोषकरी नृतमित्रमहो नृतनिन्द्यकरी विजयादशमी नवसिद्धिकरी। विजयादशमी पर्वणः शुभकामनाः। बालाः विजयदशमी पर्वणा प्राप्तया धर्मशिक्षया यूयं राष्ट्र समुन्नायको भवथ। अस्माकं प्रियाः राष्ट्र समुपासकाः श्रोतारः, इदानीं क्रमः एकं भारतं श्रेष्ठं भारतं भागस्य। अस्मिन् प्रभागे संस्कृत, हिंदी, मराठी, गुजराती, पंजाबी, नेपाली भाषाः अवलम्ब्य वाक्यं ज्ञापयति अस्माकं सहयोगी दीपक सोलंकी। एक भारत श्रेष्ठ भारत। हिंदी। मनुष्य अपने गुणों द्वारा पूज्य होता है, न कि आयु, लिंग, रूप या शारीरिक आकृति द्वारा। संस्कृत। गुणाः पूजा स्थानम न च लिंगः न च वयः न च आकृतिः। नेपाली। गुण द्वारा ने व्यक्ति पूजित हुन्छ, न कि आयु, चिन्ह, रूप या आकृति लई। मराठी। वय, लिंग, रूप, आकृति द्वारे न्वे तर गुणामळे मनुष्य पूज्य ठरतो। गुजराती। माणसनी पूजा तेना गुणोથી થાય છે અને તેની ઉંમર, લિંગ, દેખાવ કે શરીરની આકૃતિ દ્વારા નહીં। પંજાબી। गुणा नाल ही मनुख सत्कार दे योग हुंदा है। उमर, लिंग, शकल जन कद काठ नाल नहीं। समागता अस्ति अवसान वेला। अयि सुहृद वर्याः प्रियाः श्रोतारः, भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यं ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकं ईमेल सङ्केतः वर्तते nsd sanskrit@gmail.com। आगामिनि सप्ताहे अस्मिन् एव समये नूतनम् अङ्कम् आदाय पुनः उपस्थापयिष्यामः। अहं डॉक्टर साधना शर्मा सर्वेभ्यः सादरम् अभिवादये। शुभं मङ्गलम्।